श्रीगुरुपादुकाभ्याम् नताययो श्रीपतितां समीयुः कदाचिदप्याशु दरिद्रवर्याः मूकाश्च वाचस्पतितां हिताभ्याम् नमो नमः श्रीगुरुपादुकाभ्याम् पदार्थाभ्याम् नानाविमोहादि निवारिकाभ्याम् नमज्जनाभीष्ट ततिव्रताभ्याम् नमो नमः श्रीगुरुपादुकाभ्याम् मौली व्रजरत्नकान्ति सरिद्विराज झषकन्यकाभ्याम् नृपत्वदाभ्याम् नतलोकपन्तेः नमो नमः श्रीगुरुपादुकाभ्याम् पापान्धकारार्क परम्पराभ्याम् पापत्रयाहीन्द्र खगेश्वराभ्याम् जाड्याभिसंशोषणवाडवाभ्याम् नमो नमः श्रीगुरुपादुकाभ्याम् क्षमादिषड्ग प्रदवैभवाभ्याम् समाधिदान व्रतदीक्षिताभ्याम् रमाधवाङ्घ्रि स्थिरभक्तिदाभ्याम् नमो नमः श्रीगुरुपादुकाभ्याम् स्वार्चापराणाम् अखिलेष्टदाभ्याम् स्वाहा सहायाक्ष धुरन्धराभ्याम् स्वान्ताच्च भाव प्रदपूजनाभ्याम् नमो नमः श्रीगुरुपादुकाभ्याम् कामादिसर्प व्रजगारुडाभ्याम् विवेकवैराग्य निधिप्रदाभ्याम् बोधप्रदाभ्याम् धृतमोक्षदाभ्याम् नमो नमः श्रीगुरुपादुका